श्रृणुयामदेवा भद्रं पश्येमाक्षरवियत्रः स्थिरैरङ्गैस्तुष्टुवागुं स्वस्ति नो विवर्षेमहि देवहितं जदायुः शतमेन्नो शरदो वनितदेवा जत्रा नक्षत्राजरसं तनूनं मा पुत्रासो यत्र पितृभवन्ति मानो मर्यादिकतायुर्गन्तो अदितिर्योरदितिरन्तरिक्षमदितिर्माता ईश पिता स पुत्रः विश्वे देवाः अदितिः पञ्चजनाद्रिया तन्माद्य भव शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरपतयः शान्तिर्वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः सामा शान्तिः धियं मा यतो यताः समीहन्तनो अभयं कुरु तन्नः करो प्रजाभ्यो वयन्नः पाशुभ्यः शुभशान्ति भवतु पूर्वस्वः देवी प्रपन्नाथ हरि प्रसीद प्रसीद मातर जगतो खिलस्य प्रसीद विश्वेश्वरपाय विश्वं तमीश्वरी देवी चराचरस्य पूर्वस्वः ध्यानं ध्यानार्थी